ॐ आञ्जनेयाय नमः। ॐ महावीराय नमः। ॐ हनुमते नमः। ॐ मारुतात्मजाय नमः। ॐ तत्त्वज्ञानप्रदाय नमः। ॐ सीतादेवीमुद्रप्रदायकाय नमः। ॐ अशोकवनकाचित्रे नमः। ॐ सर्वमायाविभञ्जनाय नमः। ॐ सर्वबन्धविमुक्ते नमः। ॐ रक्षोविध्वंसकारकाय नमः। ॐ परविद्यापरिहाराय नमः। ॐ परशौर्यविनाशनाय नमः। ॐ परमन्त्रनिरकार्ते नमः। ॐ परयन्त्रप्रभेदिकाय नमः। ॐ सर्वग्रहविनाशिने नमः। ॐ भीमसेनसहकृते नमः। ॐ सर्वदुःखहराय नमः। ॐ सर्वलोकचारिणे नमः। ॐ मनोजवाय नमः। ॐ पारिजातधूम्रोलस्ताय नमः। ॐ सर्वमन्त्रस्वरूपवते नमः। ॐ सर्वतन्त्रस्वरूपिणे नमः। ॐ सर्वयन्त्रात्मिकाय नमः। ॐ कपीश्वराय नमः। ॐ महाकायाय नमः। ॐ सर्वरोगहराय नमः। ॐ प्रभवे नमः। ॐ बलसिद्धिकराय नमः। ॐ सर्वविद्यासम्पत्प्रदायकाय नमः। ॐ कपिसैननायकाय नमः। ॐ भविष्यचतुराणाय नमः। ॐ कुमारब्रह्मचारिणे नमः। ॐ रत्नकुण्डलदीप्तिमते नमः। ॐ सञ्चलाद्वालसन्नदलम्बमानसिकोज्ज्वलाय नमः। ॐ गन्धर्वविद्यातत्त्वज्ञाय नमः। ॐ महाबलपराक्रमाय नमः। ॐ कारागृहविमुक्ते नमः। ॐ शृङ्गालबन्धमोचकाय नमः। ॐ सागरोत्तरकाय नमः। ॐ प्राज्ञाय नमः। ॐ रामदूताय नमः। ॐ प्रतापवतये नमः। ॐ वानराय नमः। ॐ केसरीसुताय नमः। ॐ सीताशोकनिवारकाय नमः। ॐ अञ्जनागर्भसम्भूताय नमः। ॐ बालार्कसदृश्याननाय नमः। ॐ विभीषणप्रियकराय नमः। ॐ दशग्रीवकुलान्तकाय नमः। ॐ लक्ष्मणप्राणदात्रे नमः। ॐ वज्रकायाय नमः। ॐ महाद्युते नमः। ॐ चिरञ्जीविने नमः। ॐ रामभक्ताय नमः। ॐ दैत्यकारविघातकाय नमः। ॐ अक्षहन्त्रे नमः। ॐ काञ्चनाभाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ महातपस्ये नमः। ॐ लङ्किनीभञ्जनाय नमः। ॐ श्रीमते नमः। ॐ सिंहिकाप्राणभञ्जनाय नमः। ॐ गन्धमादनशैलस्थाय नमः। ॐ लङ्कापुरविदाहकाय नमः। ॐ सुग्रीवसचिवाय नमः। ॐ धीराय नमः। ॐ शूराय नमः। ॐ दैत्यकुलान्तकाय नमः। ॐ सुरार्चिताय नमः। ॐ महातेजस्वी नमः। ॐ रामचूडामणिप्रदाय नमः। ॐ कामरूपिणे नमः। ॐ पिङ्गलाक्षाय नमः। ॐ वाग्निमैनाकपूजिताय नमः। ॐ कबलीकृतमार्ताण्डमण्डलाय नमः। ॐ विजितेन्द्रियाय नमः। ॐ रामसुग्रीवसंदात्रे नमः। ॐ महारावणमर्दनाय नमः। ॐ स्फटिकाम्बाय नमः। ॐ वागदीशाय नमः। ॐ नवव्याकृतपण्डिताय नमः। ॐ चतुर्बाहुवे नमः। ॐ दीनबन्धवे नमः। ॐ महात्माय नमः। ॐ भक्तवत्सलाय नमः। ॐ सञ्जीववनगात्रे नमः। ॐ शुचये नमः। वाग्मिने नमः। ॐ दृढवत्ताय नमः। ॐ कालिनेमि प्रमदनाय नमः। ॐ हरिमर्कटमर्कटाय नमः। ॐ दान्ताय नमः। ॐ श्यान्ताय नमः। ॐ प्रसन्नात्मने नमः। ॐ शतकण्ठमदाप्रहृते नमः। ॐ योगिने नमः। ॐ रामकदालोलाय नमः। ॐ सीता अन्वेषणपण्डिताय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ वज्रनखाय नमः। ॐ रुद्रवीर्यसमुद्भवाय नमः। ॐ इन्द्रजित्प्रहित अमोघब्रह्मास्त्रनिवारकाय नमः। ॐ पाद्मध्वजाग्रसंवासिने नमः। ॐ शरपञ्जरभेदिकाय नमः। ॐ दशबाहुवे नमः। ॐ लोकपूज्याय नमः। ॐ जाम्बवती प्रीतवदनाय नमः। ॐ सीतासमेत श्रीरामपादासेवाधुरन्धराय नमः। इति श्री आञ्जनेय अष्टोत्तर शतनामावलिः।